चित्ते प्रसन्ने भुवनं प्रसन्नं, चित्ते विषन्ने भुवनं विषन्नम्। अतोऽभिलाषो यदि ते सुखे स्यात् चित्त प्रसादे प्रथमं यतस्व। चित्त प्रसादे सुखाभिलाषे च सदा यत्नशीलाः प्रियप्रेक्षकाः। प्रसन्नचेतसा भुवने संस्कृतां प्रसन्नताम् अपि प्रसारयतु कामाः वयं वार्तावल्याः उपस्थिताः स्मः। भवतां भवतीनां च विषन्नतां दूरीकर्तुं प्रस्तूयमानम् अभिनवम् अङ्कमादाय अहमेष नारायणदत्तः अहं च एषा दीप्तिः नमस्कुर्वः संस्कृतपारङ्गतान् सर्वान् च संस्कृतप्रियान्। दीप्ते मन्ये यत् तथाविधं संस्कृतप्रसारवर्धनं न बहुमन्तव्यं यस्मिन् संस्कृतप्रसारे भाषायाः अवगम्यमान वृद्धिदशायां कथञ्चित् ज्ञात्वा अज्ञात्वा अपि भाषाश्रीः खण्डिता भवति। उचितम् उक्तं नारायणदत्त। परम् एतदपि सह एव अवधातव्यम् अस्माभिः यत् तथाविधं भाषाश्रियः खण्डनमपि बहुमन्तव्यं यद् अग्रे संस्कृतप्रसारवर्धनम् इतः अपि वर्धयेत्। वस्तुतः तु मतद्वयमेव उचितम्। अत एव मतद्वयं पक्षद्वयं च ससम्मानं परीक्ष्य मध्यवर्ती मार्गः एव अस्माभिः आश्रयणीयः। निस्संशयम्। वस्तुतः मतद्वयस्य पक्षद्वयस्य वा समर्थकमस्ति अस्मदीयम् एतत् सुभाषितम्। या वृद्धिर्बहुमन्तव्या या वृद्धिः क्षयमावहेत् क्षयोऽपि बहुमन्तव्यो यः क्षयो वृद्धिमावहेत् यः क्षयो वृद्धिमावहेत्। जो वृद्धि या उन्नति भविष्य में नाश का कारण बन जाए उसे अधिक महत्व नहीं देना चाहिए और उस क्षय का या अवनति का भी बहुत आदर करना चाहिए जो आगे जाकर अभ्युदय का कारण बन जाए। The progress which paves the way for future doom must not be given much importance, while the losses which may lead to progress in future should always be welcomed. अतीव हृद्यं न वृद्धिर्बहुमन्तव्या अथ क्षयोऽपि बहुमन्तव्यः आपाततः अतुल्यकथनद्वयमेतत्। नूनम् अतुल्यमेतत्। दर्शकाः वस्तुतः सम्पूर्णे अपि संसारविषये पक्षद्वयं तु निहितं भवति एव। परं सांसारिकं पक्षद्वयम् आधृत्य एव वयं सत्यं सम्पूर्णं सटीकं च वार्ताजगतः वैविध्यं प्रस्तोतुं सिद्धा भवामः इति परिचयः अस्माकम्। तदर्थं तु चिरपरिचिते अस्मदीये केन्द्रज प्रभागे प्रवाही वार्ताः उपस्थाप्यन्ते अस्माभिः। प्रधानमंत्री नरेंद्र मोदी कृषि क्षेत्रीय विधित्रयस्य प्रत्यावर्तनाय उद्घुष्टवान्। राष्ट्रं सम्बोधयन् प्रधानमंत्री एतदपि सूचितवान् यत् संसदः आगामि सत्रे विधित्रयमेतत् प्रत्यावर्तयितुं संवैधानिकी प्रक्रिया पूर्णयिष्यते। एतेन सह एव कृषिक्षेत्रसम्बद्धान् विषयान् आश्रित्य प्राशासनिकनिर्णयार्थम् उच्चस्तरीया समितिः अपि सङ्घटयिष्यते। महाराज्ञ्याः लक्ष्मीबाई वर्यायाः जन्मदिनावसरम् अभिलक्ष्य प्रधानमन्त्री नरेंद्र मोदी झांसीनगरे राष्ट्ररक्षासमर्पणपर्वणः समापनसमारोहे भागं गृहीतवान्। रक्षाक्षेत्रे आत्मनिर्भरभारताख्यम् उपक्रमं प्रवर्धयितुं स्वदेशस्तरीयप्रविधेः प्रयोगपुरस्सरं विकसितानि उपकरणानि सशस्त्रबलप्रमुखेभ्यः सः समर्पितवान्। रक्षामंत्री राजनाथ सिंह लेह क्षेत्रीय 1962-तमवर्षस्य युद्धे शौर्यप्रदर्शकेभ्यः वीरभटेभ्यः रेजाङ्ग्लास्थाने श्रद्धाञ्जलिं समर्प्य तत्र नूतनयुद्धस्मारकमपि उद्घाटितवान्। अत्र रक्षामन्त्रिणा उक्तं यदस्मदीयं सैन्यबलं मातृभूमेः एकैककणरक्षणार्थं शौर्यपूर्वकं युद्धं करिष्यति जेष्यति च।
प्रायः 20 मासेभ्यः पश्चात् श्रीकर्तारपुरसाहिब इत्याख्याः वीथेः सञ्चालनम् आरब्धम्। गुरुपर्वतः पूर्वं केन्द्रप्रशासनस्य एषः महत्त्वपूर्णः निर्णयः भक्तेभ्यः अतीव भावपूर्णः सिद्धः। तावत् बुधवासरे एव श्रद्धासमन्वितः प्रथमः यात्रिकसमूहः दरबार साहिब इत्यत्र शीर्षावनमनाय आत्मानम् उपस्थापयितुं गतवान्। देवदीपावल्याः अवसरे वाराणस्याः गङ्गातटे विशेषायोजनम् अनुष्ठितम्। कार्तिकमासस्य पूर्णिमातिथौ देवदीपावलीपर्व अभिलक्ष्य पवित्रनद्योः गङ्गा यमुनयोः सिद्धप्रसिद्धेषु तटेषु जनाः दीपान् दीपयन्ति। जगति ख्याताम् इमां धर्मसंस्कृतिरिक्तरूपां परम्परामेव देवदीपावलीरूपेण जनाः निरूपयन्ति। तावदस्मिन् विशेषे दिवसे लक्षशः जनाः पावनेषु नदीसरोवरादिषु विशेषस्नानम् आचरितवन्तः। संयुक्तराष्ट्रसुरक्षापरिषदि भारतेन पाकिस्तानं पुनरपि भर्सितम्। उक्तं च यदेतस्मादपि विशेषमञ्चात् पाकिस्तानं वारं वारं जगत्सम्भ्रमयति। तावत् सुरक्षापरिषद्द्वारा अवैधरीत्या निगृहीतानि क्षेत्राणि यथाशीघ्रं रिक्तानि कर्तुं निर्दिष्टमस्ति। क्रिकेट् क्रीडायां भारतन्यूजीलैण्डयोः मध्ये अनुवर्तमानायाः स्पर्धात्रयात्मिकायाः 20-20 क्षेपचक्रीयायाः शृङ्खलायाः राञ्च्यां द्वितीयं द्वन्द्वं भारतेन जितम्। तृतीया अन्तिमा च स्पर्धा रविवासरे कोलकातायां भविष्यति। प्रियदर्शकाः, जानीयुः एव भवन्तः यत् संस्कृतापरपर्यायभूतः विविधपुरस्कारैः विभूषितः सम्प्रति परं कालेन यशः शेषायितः च अस्ति जातः आचार्यः सत्यव्रतशास्त्रीवर्यः इति। तस्य एव विद्वद्वर्यस्य दिवं प्रयातस्य प्रोफेसर् सत्यव्रतशास्त्रीवर्यस्य सांस्कृतं सुकृत्यं प्रस्तुमः वयम् एतेन स्मरणाञ्जलिस्तबकेन। भारतस्य एकेन अद्वितीयेन सूर्येण सम्पूर्णे संसारे स्वीय संस्कृतकिरणैः ईदृशः प्रसारः प्रापितश्च येन सहस्राधिकानि प्रतिभारूपी युवकमलानि जातानि विकसितानि। सत्यव्रतशास्त्री इति नाम्ना समादृतः संस्कृताकाशस्य अयं भास्वान् तेजः पुञ्जः संस्कृत जगते जातः सदा प्रातः स्मरणीयः वन्दनीयश्च। परञ्च शाश्वत सत्यं निध्याय स्वकीयं देदीप्यमानं नश्वर देहं विमुच्य स्वकीर्त्या एव महामहोपाध्यायः आचार्य सत्यव्रतशास्त्री जातः चिरस्मरणीयः शिक्षा जगतः अखिलाकाशे। सारस्वत साधना निरतेन संस्कृतव्रतिना तपोमूर्तिना च आचार्य सत्यव्रतशास्त्रिणा आयुषः 91 वर्षावधिं यावत् प्रतिदिनं संस्कृतसर्जनापूर्वकं पुनरपि स्वर्णमयो साहित्यिकयुगस्य कृतम् आसीत् विनिर्माणम्। तत्र आग्नेयदेशीय रामायणविषये एव तत्र प्रथमो भागः सम्प्रति प्रसिद्धिं गतः। द्वितीये भागे अहं सम्प्रति आत्मानं व्यापारयामि। स भागश्च लाओस् कम्बोडिया देशद्वयम् अभिलक्ष्य मया प्रणीयते। तत्रत्या रामकथा। दिल्ली विश्वविद्यालयम् अतिरिच्य आचार्य सत्यव्रतशास्त्रिणा विश्वस्य 3 महाद्वीपेषु प्रसिद्धेषु 6 विश्वविद्यालयेषु अनेकवर्षाणि यावत् संस्कृतस्य व्यापकम् अध्यापनकार्यं कृतम्। 5-6 वर्षपर्यन्तं तैः विभागस्य अध्यक्षं कृतं। तदनन्तरं च कलासङ्कायस्य अधिष्ठातारूपेण अपि तैः अनेकानि कार्याणि कृतानि। किन्तु तत्पश्चात् यदा आपातकालः आपतितः तर्हि ते कारावासग्रस्ताः जाताः। तदनन्तरं तैः राष्ट्रीयपटले संस्कृतज्ञ प्रचारकरूपेण तैः कार्यं कृतं। डॉक्टर सत्यव्रतशास्त्रिणः अस्मभ्यं
संस्कृतव्याकरणम् अष्टाध्यायीं पाठितवन्तः, लघुसिद्धान्तकौमुदीं पाठितवन्तः। अतीव सुबोधा सरला च आसीत् तेषाम् अध्यापनपद्धतिः। विशेषतः छात्राभिः सह छात्रैः सह तेषां व्यवहारः अतीव ऋजुतापूर्णः, आत्मीयतापूर्णः च अवर्तत सदैव। जगति इदं प्रसिद्धं यत् आचार्य सत्यव्रत शास्त्रिणा थाईलैंड देशस्य राजकुमारी महाचक्री श्रीन्थोर्न वर्या शताधिक ग्रन्थैः विशेषतः रामायणादि महाकाव्यैः संस्कृताध्ययनं प्रति सविशेषं प्रेरिता। On memories about myself as his student entitled Her Royal Highness Princess Mahachakri Sirinthorn, Unforgettable Memories. In the book he relived my Sanskrit life and our relations as Guru and Shishya. I felt very honored and grateful to him for engraving my name in the realm of Sanskrit world. दक्षिण पूर्वेशिया क्षेत्रे श्रीराम कथायाः कीदृशः विपुलः प्रसारः आसीत् तद् विज्ञाय तेन विशेषतः थाईलैंड देशीयां मान्यताम् आलक्ष्य श्रीरामकीर्ति महाकाव्यम् अपि विरचितम्। एतेन महाकविना थाईलैंड देश प्रवासे रामकीर्ति महाकाव्यस्य रचनां कृत्वा वैदेशिकेषु रम्या रामायणी कथायाः भारतीय संस्कृतेश्च कियत् प्रचारः प्रसारश्च कृतः। अहं मन्ये तत् रामकीर्ति महाकाव्यस्य प्रसादरूपेण ते अधुना वैकुण्ठसदने कविरत्नरूपेण विराजिताः जाताः। भवितव्यानां द्वाराणि भवन्ति सर्वत्र इति नाम्ना त्रिषु भागेषु एकः बृहत्तमः प्रायः आत्मकथात्मकः ग्रन्थः अपि विरचितः आसीत् आचार्य सत्यव्रत शास्त्रिणा। नानादेशाः मया गमिकर्मी कृताः, स्वदेशेऽपि नानास्थानानि अहं गतवान्। तत्र मया किं दृष्टं, कैर्विद्वद्भिः मम सम्पर्को जातः, तैः कथं विधा चर्चा सह प्रवर्तिता, नाना विषयान् अधिकृत्य नैके शास्त्रीयाः विषयाः अपि तत्र विमृष्टाः। एवं तत्र बहु ज्ञानम् अत्र समाहितं वर्तते। पद्मश्रीः पद्मभूषणम् इति अनयोः सम्मानेन सम्मानितः आचार्य सत्यव्रत शास्त्री वस्तुतः स्वकीयैः अनुसन्धानपरक शब्द संपदा युताभिः कृतिभिः शिष्य संप्रदाय युक्तैः देशैश्च सदा सर्वदा स्मरिष्यते निश्चप्रचम्। वार्तावली कृते विशेषवृत्तेन सह सुनीलः जोशी। नूनं दिवं प्रयातः संस्कृत प्रतिमूर्तिरूपः शास्त्रीवर्यः देश विदेशेषु अनेकान् जनान् संस्कृतं प्रति आकृष्टवान्। अथ अग्रेपि अशेष ग्रंथ रचयित्री रूपेण यशः शेष स्वरूपः संस्कृत पुरुषः सुकविः सह प्रेरयेत् सर्वान्। विविध ग्रन्थानां प्रणेता स सुकविः तु बाल्यतः एव आसीत्। सुहृद्दर्शकाः कश्चन अपि बाल्यतः काव्यप्रणयनम् आरभ्य युवावस्थायाम् एव महतीं प्रतिष्ठां प्राप्नुयात् इति प्रायशः न पश्यामः। परं कविः तु भवति प्रजापतिरूपः स्वयम्, अतः किमत्र असम्भवम्? सर्वथा सत्यमुक्तं भवत्या। दर्शकाः अत एव अद्य तृज्या प्रभागीये साक्षात्कारक्रमे सुकविना प्रत्युत्पन्नमतिना युव संस्कृत मनीषिणा डॉक्टर अरविंद तिवारी वर्येण सह साधितं संवादं भवत्सम्मुखम् उपस्थापयामः। नमो नमः। अद्य अस्माभिः साकं सम्भाषणार्थम् अत्र समुपस्थितोऽस्ति संस्कृतवाङ्मयकोविदः साहित्यसौहित्यसमर्जितमेधा मण्डितः संस्कृत संस्कृति समाराधन तत्परः बाणभट्ट साहित्य सम्मान बाल साहित्य पुरस्कार सन्निभैः बहुविधैः पुरस्कारैः सम्मानितः
संस्कृतमहाकाव्यकारः साहित्यकारश्च डॉक्टर अरविन्द तिवारीवर्यः, यो हि अरविन्दरामायणम् इति रचनेन विशेषतः संस्कृतसाहित्यजगति महाकाव्यकारत्वेन प्रसिद्ध्यति। मान्यमहोदय, भवतः अस्मिन् वार्तावली कार्यक्रमे हार्दं स्वागतं व्याहरामि। धन्यवादः। मान्यमहोदय, भवान् खलु संस्कृतयुवकवी। अहं प्रष्टुमिच्छामि यत् भवतः रचनाप्रक्रिया कीदृशी भवति, भवता कीदृश्यो रचनाः प्रणीताः, निज काव्ययात्राविषये संक्षिप्य श्रोतृजनेभ्यः प्रतिपाद्यताम्। मदीया काव्ययात्रा 2000 ईस्वीयवर्षतः मन्ये प्रवर्तमाना वर्तते। यदा अहं शास्त्रीकक्षायां काशीहिन्दुविश्वविद्यालये पठन्नासं तदानीमेव मया रच्यते स्म। तत्र काश्याम् अस्माकं प्रातस्मरणीयाः गुरुवर्याः आचार्यवासुदेवद्विवेदीमहोदयाः आसन्, येषां सार्वभौमसंस्कृतप्रचारसंस्थानं सम्पूर्णेऽपि संसारे सुविदितमस्ति। तत्रत्यः अहम् अन्तेवासी अस्मि। ते एव मां सर्वमपि अशिक्षयन्। यदस्माकं गुरुवर्याः द्विवेदीमहोदयाः आसन्, मन्ये तेषामेव संस्कृतरक्तः अस्माकं शरीरे तत्र रक्तधारा प्रवहति इति। अतः संस्कृतस्य विकासः प्रचारप्रसारः केन प्रकारेण भवेत्, मया सः प्रकारः काव्यप्रकारः एव चितः। काव्यरचनेन संस्कृतस्य प्रचारः प्रसारः मया विधीयमानो वर्तते। आदौ तु मया तत्र विविधाः कविताः रचिताः। याः कविताः भारतोदयपत्रिकायां, संस्कृतामृतपत्रिकायां, पुनश्च वाराणसीतः प्रकाश्यते गाण्डीवं, तत्र प्रकाश्यन्ते स्म। ततः या यात्रा आरब्धा सा यात्रा अनुदिनं वर्धमाना एव वर्तते। मया मन्ये 21 तत्र कृतयः रचिताः सन्ति। तत्र विशिष्टम् अनुष्ठानं मदीयं वर्तते, छन्दः परम्परा रक्षणार्थं तत्र काव्यामृतवर्षिणी पत्रिकायाः प्रकाशनम्। अहम् अत्र प्रष्टुमिच्छामि यत् प्रत्येकमपि भाषा निज नूतनरचनाकारैः नूतनाभिः साहित्यिकविधाभिः एव समृद्धा भवति। परं तथैव संस्कृते अपि भाव्यमस्ति। तत्रापि नूतनरचनाकाराः लिखेयुः, रचनां कुर्युः, एवं नूतनविधासु लिखेयुः। यथा सम्प्रति अन्ये लिखन्तः सन्ति, केचन हाइकु प्रभृतिषु छन्दस्सु अपि लिखन्ति। तथैव संस्कृते इदं दृश्यते यत् रचनाकाराः छन्दोबद्धरचनायै विशेषतः विवशीक्रियन्ते उत वा बाध्याः विधीयन्ते। तद्विषये भवान् खलु महाकाव्यकारः, तद्दृशा महाकाव्यकारत्वेन किमस्ति भवतः अभिमतं, कृपया उच्यताम्। एतत्तु अतीव प्रासङ्गिकं भवद्भिः पृष्टम्। एवं, यतोहि संस्कृतरचनासु वैविध्यम् आदिकालतः एव वर्तते। अस्तु, किन्तु कथं न अस्माकं कविभिः सा परम्परा तत्र अनुष्ठिता, एवं कथं प्रसिद्धछन्दोबद्धमेव महाकाव्यं रचितम्, एवं हायकु, तानका, सीजो प्रभृतिभिः यत् किञ्चित् अपि तत्पद्यैः विरच्यते तदस्तु अस्ति, तेषामपि स्वागतं, न कश्चित् विरोधः। अनेनापि रचनेन अस्माकं संस्कृतस्य विकासः एव भवति, किन्तु स मार्गः महाकवीनां मार्गः न वर्तते। अतः अस्माभिः छन्दः परम्परा रक्षणार्थं अवश्यमेव महाकवीनां मार्गः एव तत्र समाश्रयणीयः। तेनैव संस्कृतस्य विकासः भवितुम् अर्हति, न तु वैदेशिकछन्दसाम् अनुकरणेन इति अस्माकं कश्चन तत्र अनुरोधः वर्तते। एवं, भवता प्रोक्तं यत् छन्दोरक्षणाय महाकवीनां मार्गः अवलम्बनीयः। एवं तु भवान् गद्य, पद्य, नाट्य, उपन्यास, गलज्जलिका सर्वासु विधासु सिद्धहस्तः। परम् अहमत्र प्रष्टुमिच्छामि यत् महाकाव्यकारत्वेन भवद्भिः अधुना यत् लिखितमस्ति अरविन्दरामायणम्। एवं तु रामायणकाव्यानि बहुविधानि सन्ति। तत्र प्रत्येकं राज्येषु मन्ये पृथक् पृथक् रामायणकाव्यानि चलन्ति। वाल्मीकिरामायणम् आदिमं काव्यमस्ति। ततः अस्मिन् रामायणे का खलु नूतना उद्भावना भवद्भिः विहिता, कोऽत्र विशेषः, तद्विषये प्रतिपाद्यताम्। बहूनि तत्र रामायणमहाकाव्यानि देशे देशान्तरे विराजन्ते।
तत्र अरविन्दरामायणस्य किं वैशिष्ट्यं किमौचित्यम् इति भवन्तः शृण्वन्तु। मया चिन्तितं कदाचित् यत् या तत्र भगवता श्रीरामेण यात्रा कृता वर्तते, वनस्य यात्रा, वनवासः इति यः उच्यते, तत्र दोषभाग का कृता वर्तते, कैकेयी। एवं किन्तु मातुः कैकेय्याः यादृशम् अवदानम् अस्ति तादृशम् अवदानं प्रायशः भारतीयाः नार्यः कुर्वन्ति। एवमेव राष्ट्ररक्षणार्थं भारतीयमहिलाः महिष्यः स्वपुत्रान् अपि त्यजन्ति। एवं अतः भगवता श्रीरामेण प्रार्थिता, बहुधा निवेदिता माता कैकेयी, हे मातः तव पार्श्वे पितुः वरदानद्वयं सुरक्षितं वर्तते, त्वयैव एतत् कार्यं कर्तुं शक्यते, अतः कृपया मम निवेदनं स्वीकुरु। कार्यकाले यदाभिषेककालः आगमिष्यति तदानीम् इदमेव तत्र याचनीयं यत् रामः वनं प्रति गच्छेत्, भरतः राज्यं करोतु। एषा नूतना परिकल्पना। आमाम्, अपरिकल्पना प्रमाणेन साकं वर्तते। एवं अन्यत्रापि सर्वत्र लिखितमस्ति। अत एव मातुः कैकेय्याः माध्यमेन सः वनं प्रति गतवान्। अतः लाञ्छन पङ्क प्रक्षालनार्थं मया एतत् अरविन्दरामायणं श्रीरामचरितं रचितमस्ति। अस्तु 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 आचार्य, अस्तु। सम्प्रति अहं पुनः प्राकृतम् एव अनुसरामि। सद्य एव भवन्तः साहित्य अकादमी पक्षतः बालसाहित्यपुरस्कारेण पुरस्कृताः सन्ति। तत्र वयमपि इमे दर्शकाः अपि श्रोतुकामाः सन्ति यत् किमपि बालपद्यम् अत्र श्रावयन्तु इति। मातः स्वदेशसेवा नितरां जनैर्विधेया, पुत्राः समेऽपि लोकैः सेनासु प्रेषणीयाः। देशः विशाल एषः प्रतिवेशि चीनदृष्टः, प्रतिवेशि पापि क्षुब्धः तनयैर्हृदावधेयः। मातः स्वदेशसेवा नितरां जनैर्विधेया, पुत्राः समेऽपि लोकैः सेनासु प्रेषणीया। शोभनम् आचार्य, अतीव कर्णपेयम् इदं गीतं बालगीतम् अस्ति। भवता निजसमयः वार्तावल्यै कल्पितः सम्भाषणार्थं तदर्थम् अहं भवते अकैतवकृतज्ञतां समर्पयामि। सादरं नमो नमः। सादरं नमो नमः। वार्तावलीं प्रति भवन्तं प्रति धन्यवादान् अहं प्रयच्छामि। नमो नमः। नमो नमः। रुचिकरः संवादः। नारायणदत्त, मन्ये यत् कविलिखितं तत् कथितं वा वचनं गीत संगीत संहतिं प्राप्य विशेषतः स्मरणीयतां भजते इति। अतएव तु अस्मदीय संस्कृतग्रन्थेषु कविवचनानि यानि काव्यानि महाकाव्यानि वा तानि सर्वाणि गेयताम् एव प्राप्य अमृतत्वाय कल्पन्ते। प्रिय प्रेक्षकाः, एतदेव मूलं यद् वयमपि अन्यत् प्रकारकं काव्यं यत् अनुवादस्वभावकं भवति तद् गीतानुवादस्पर्धया प्रसारयितुं दत्तमनस्काः। मया स्वीया कथाया श्राविता त्वं कथं मरोदः। कथञ्चित् एवम् अनूदितुं स्पर्धागीतमेतत् स्मरन्ति न वा? जो हमने दास्तां अपनी सुनाई, आप क्यों रोए? जो हमने दास्तां अपनी सुनाई, आप क्यों रोए? तबाही तो हमारे दिल पे आई, आप क्यों रोए? लता मंगेशकर स्वर संयुतस्य एतस्य गीतस्य यथा शुद्धम् अनुवादं यथा शीघ्रं प्रेषयन्तु भवन्तः। ततः अग्रिमे एव अंके गीतानुवादस्पर्धायाः विजेतृनाम्नः उद्घोषणा करिष्यते अस्माभिः। अधुना तु भवत् प्रेषित प्रतिस्पन्दनैः ओतप्रोतानां पत्राणां माध्यमेन स्ववर्धितोत्साह विषयम् उद्घोषयामः।
एतेन भवदीय स्नेहराशिपरेण उद्घोषणेन सह एव समापयामः वार्तावल्याः अद्यतनाङ्कम् अधुना। पुनः संस्कृतिमयं नूतनम् अङ्कं प्रस्तोतुं भवत् समक्षम् अग्रिमे सप्ताहे उपस्थिताः भविष्यामः। तावत् परिशीलयन्तु सर्वे संस्कृतागारम्, अनुशीलयन्तु च संस्कृतिसंसारम्। पुनः पुनरस्तु नमोऽस्माकम्। सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहम् पाणिनीयं प्रवेशाय लघु सिद्धान्त कौमुदीम् अथ संज्ञा प्रकरणम्। Jab